ॐ शनैश्चराय नमः। अथ शनैश्चरस्तोत्रम् विनियोगः। श्रीगणेशाय नमः। अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप छन्दः शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडाम् तस्मै नमः श्रीरविनन्दनाय। सुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान् दानैर्लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाते तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारी गजुःसाममूर्ते तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रन्ध्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। अथ महाकाल शनिमृत्युञ्जयस्तोत्रम् विनियोगः। ॐ अस्य श्री महाकाल शनि मृत्युंजय स्तोत्र मंत्रस्य पिप्पलादर्शी अनुष्टुप छंदो महाकाल शनिर्देवता संबीजं माय शक्ति कालपुरुषायिते कीलकं मम अकाल मृत्युर्निवारणार्थे पाठे विनियोगः। श्री गणेशाय नमः।
नीलाद्रिशोर्भाञ्जितदिव्यमूर्तिः खड्गो त्रिदण्डे सरचापहस्तः शम्भुर्महाकालशनिः पुरारेर्जयात्यशेषासुरनाशकारे मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्वितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अपमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनिमृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणम् शनिमन्त्रप्रभेदाये तैर्युक्तं यस्तवं शुभं प्रतिनाम चतुर्यन्तं नमोऽन्तं मनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवोऽधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकारणम् आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतंस्त्रेषु तच्छृणुस्व महेश्वरे ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् मोहग्रं मूर्धिं विन्यस्य मुखे वैवस्तवं न्यसेत् गले तु विन्यसेन्मन्दं बाह्वोर्महाग्रहं न्यसेत् यदि न्यसेन्महाकालं गुह्ये क्रीशतनुं न्यसेत् जान्वोत्तुण्डुचरं न्यास्त पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनोस्यार्वः पठेन्नरः कल्पादियुगभेदांश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रद्भवाद्याद्वान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः शौर्ये च नमस्तेस्तु गाण्डयोर्विन्यसेद्रुतुन् श्रावणं भावयेत् दक्षिणोर्नमः कृष्णानिभाय च महोग्राय नमो भारदं तथा श्रवणयोर्न्यसेत् नमो वैदुर्निरीक्षाय चाश्विनं विन्यसेन्मुखे नमो नीलमुखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षं न्यसेत् ब्राह्मो महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वेचोदरे न्यसेत् मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा पूर्वोऽन्यसे चैत्रमासं नमः शिवों भवाय च वैशाखं विन्यसेज्जार्वो नमः संवर्तकाय च जङ्घयोर्भावयेज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलो न्यसेत् न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावयेज्जङ्घो भयते शिष्टतमायते जानुद्येये घनिष्ठां च न्यसेत् कृष्णरुचे नमः उरुद्वये वारुणां न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेण्ड्रे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च
गर्भदेशे न्यसेद्रिस्त्रं नमः श्यामातराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् न्येषत्कृत्तिकां हृदये नमस्ते लप्रियाय च रोहिणीं भावयेद्यस्ते नमस्ते खड्गधारिणे मृगं न्येषद्वामहस्ते त्रिदण्डोल्लसिताय च दक्षोर्ध्वभावयेद्रोद्रं नमो वै बाणधारिणे पुनर्वसुं मूर्धध्व नमो वै चापधारिणे त्रिस्यं न्यसेद्रिक्षबाहो नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहो चोग्रचापायते नमः मद्यां विभावयेत्कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगर्क्षक् च नमः क्रूरग्रहाय च भावयेद्रिक्षनासाय मर्यमाणस्वयोगिने भावयेद्वामनासायां हस्तक्षमधारिणे नमः त्वांश्रं नसेद्रिक्षकर्णे कृशकान्न प्रियायते स्वातिम्ने सद्वामकर्णे नमो ब्रह्ममयायते विशाखं च दक्षनेत्रे नमस्ते ज्ञानदृश्यते विश्वम्भे भावयेक्षीर्षे सन्ध्यो कालायते नमः प्रीतियोगं भ्रुवोर्सन्धो महामन्दः नमोऽस्तु ते नेत्रयोः सन्धा वायुस्सम द्योगं भीष्मायते नमः सौभाग्यं भावयेन्नासा सन्धो फलासनाय च शोभनं भावयेत्कर्णे सन्धो पिण्यात्मने नमः नमः कृष्णयातिगण्डं हनुसन्धो विभायते नमो निर्मांसदेहाय सुकर्माणं शिरोधरे घृतिं न्येषद्रिक्षबाहो पृष्ठे छायासुताय च तन्मूलसन्धो शूलं च न्यसेद्रुग्रायते नमः तत्कुर्परे न्यसेद्गण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तङ्गुलिमूलसन्धो ध्रुवो तदङ्गुलीमूलसन्धो कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धो भूतसन्तापिने नमः तत्कुर्परे नसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यातिपातं कराग्रेषु न्यसेत्कालकृते नमः वरीयांसं दक्षपार्श्व सन्धो कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धो नमोऽस्तु ते नसेद्रिक्षोरुसन्धो च शिवं वैकालसाक्षिणे तज्जानो भावयेत्सिद्धिं महादेहायते नमः साध्यं न्यसेच्च तद्गुल्फ सन्धो घोरायते नमः न्यसेत्तदङ्गुलीसन्धो शुभं रौद्रायते नमः न्यसेद्वामारुसन्धो च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः इन्द्रे तद्गुल्फसन्धो च योगाधीशायते नमः न्यसेदङ्गुलीसन्धो नमो भव्याय वैधृतिं चर्मणि भवकर्णं भावयेद्रज्वने नमः बावलं भावयेद्रक्ते संहारक नमोऽस्तु ते कौवलं भावयेद्रस्थिं नमस्ते सर्वभक्षिणे तैतिलं भावयेन्मनसे आममांसप्रियायते गरं न्यसेद्वपायां च सर्वग्रासायते नमः नसेद्वर्जितं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावयेद्वृष्टिं नमो मुन्यग्रतेजस नमो मन्युग्रतेजस रुद्रमित्रपितृवसु वारिण्येताञ्च पञ्चज मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूत सत्मखे विश्ववेदो विधुंस्तथा मुहूर्तांश्च वामपाद नखेषु भावयेन्नमः त्यव्रताय सत्याय नित्यसत्याय ते नमः
सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते वह्निनक्तं चरांश्चैव वरुणार्य नमो नकान् मुहूर्तांश्च दक्षहस्त नखे शुभावये नमः लग्नोदयाय दीर्घाय मार्गिणे दक्ष दृश्यते वक्राय चात्रिक्रूराय नमस्ते वामदृश्यते नमस्ते वामदृश्यये वामहस्त नखेष्वन्त्य वर्णेशाय नमोऽस्तु ते गिरिशाहिर्बुध्नपूषा जपस्द्रष्टांश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत् ऊर्ध्वहस्तदक्षिणेखस्वत्यकालाय ते नमः तुलच्चस्थाय सौम्याय नक्रकुम्भगृहाय च समीरत्वष्टजिह्वांश्च विष्णुतिग्मदुतिन्यसेत् ऊर्ध्ववामहस्तनखे वन्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेद्भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृत्प्रियाय च भौमवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते घटिका न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालनुम्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनादन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता चन्द्रिशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो शराधिपः चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः
क्षतजस्तामसि शोभे स्थिरात्मा विद्युतायुतुः नमन्तो मनुरित्येषः सनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः त्रस्य मृत्युर्भयं नैव शतवर्षावधिप्रिये ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकः दिवासौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत् जन्मर्षे च सदा सौरिर्जपेदेतत् सहस्रकम् वेदगे वामवेदे वा जपेदर्धसहस्रकम् द्वितीये द्वादशे मन्दे तनवाचाष्टमेऽपि वा तत्र दासो भवेद्यावत् पठेत्तावद्रिनावधि चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयं वाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकालालये पीठे ह्यथवा जलसन्निधौ पुण्यक्षेत्रे स्वत्थमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं सत्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टृभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वार्योर्देशे देशान्तरेऽथवा न काले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं सनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित् इति मार्तण्डभैरवतन्त्रे महाकालशनिमृत्युञ्जयस्तोत्रं सम्पूर्णम्। अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इद्रिदानि च नेतारो दक्षमारी च योस्तथा सप्तर्षीणां तथान्यस्यां ता नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रं सोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायुन्योर्भसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यः स्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत् एतद् शेषतः ये तु तेजस् ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजः। नमस्कार मित्रों, पितृपक्ष का समय चल रहा है और इस पितृपक्ष में भागवत गीता के 7वें अध्याय का पठन या श्रवण बहुत ही फलदायी माना गया है।
भागवत गीता का 7वां अध्याय पितृ मुक्ति और मोक्ष से जुड़ा हुआ है। इसलिए आपको पितृपक्ष में इस भागवत गीता के 7वें अध्याय का पठन या श्रवण अवश्य ही करना चाहिए। तो चलिए आज के इस वीडियो में हम आपको भागवत गीता के 7वें अध्याय को सुनाने का प्रयास करते हैं। इस भागवत गीता के 7वें अध्याय का नाम है विज्ञान सहित तत्व ज्ञान। तो चलिए हम इसका श्रवण करते हैं। श्री भगवान उवाच मय्यासक्तमनः पार्थ योगं युज्यन्मदाश्रयः असंशय समग्रं मा यथा याज्ञसिति शृणु ज्ञानं तेऽहं सविज्ञानमिदं वच्चाम्यशेषतः यज्ञात्वा नेह भूयो नज्ञ ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कच्चिद्यत्तति सिद्धये यततामपि सिद्धानां कञ्चिन्मा वेत्ति तत्त्वतः भूमिरापो नलो वायुः खङ्मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्राकृतिरष्टधा अपरेयमितस्तज्ञा प्रकृतिं वृद्धि मे परां जीवभूता महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहङ्कृत्सन्न्यस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जयः मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं ऋषि पुण्यो गन्धः पृथिव्यां च तेजस्यास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां वृद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव शक्तिका भावा राजसास्तामसाश्च ये मत एवेति तान् विद्धि न त्वहं तेषु ते मये त्रिभिर्गुणमये भार्वै रैभिः सर्वमिदं जगत् मोहितं नाभिजातानि मामेभ्यः परमव्ययम् दैवीहोषा गुणमये मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमः मायया पृहतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जानः सुकृतिनोऽर्जुनः आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमागतिं बहूनां जन्मनामन्ते ज्ञानवान् मा प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामस्तैस्तैर्हृतज्ञानः प्रपद्यन्तेऽन्यदेवतः तं तं नियमास्थाय प्रकृत्या नियतः स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्राद्धां
तामेव विदधात्मयः स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तब्धवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्त्या यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममाव्यक्तमनन्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजातानि लोको मामजमव्ययम् देवाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कञ्चनम् इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां जरामरणमोक्षाय मामाश्रित्य यन्ति ये ते ब्रह्म तद्विदुः कृत्स्नं मध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भगवद्ज्ञानयोगो नाम सप्तमोऽध्यायः। ॐ शनैश्चराय नमः। अथ शनैश्चरस्तोत्रम् विनियोगः। श्रीगणेशाय नमः। अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् शनैश्चरप्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरः किं पुरुषो रगीन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान् दानैर्लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मः
तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहात् गतो यो न पुनः प्रयाते तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारी गजुःसाममूर्ते तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रन्ध्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। अथ महाकाल शनि मृत्युञ्जय स्तोत्रम् विनियोगः। ओम अस्त श्री महाकाल शनि मृत्युंजय स्तोत्र मंत्रस्य पिप्पलादर्शी अनुष्टुप छंदो महाकाल शनिर्देवता संबीजं माय शक्ति कालपुरुषायिते कीलकं मम अकाल मृत्युर्निवारणार्थे पाठे विनियोगः। श्री गणेशाय नमः। नीलाद्रिशोर्भाञ्जितदिव्यमूर्तिः खड्गो त्रिदण्डे सरचापहस्तः शम्भुर्महाकालशनिः पुरारेर्जयात्यशेषासुरनाशकारे मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्वितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अपमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनि मृत्युंजय स्तोत्रं ब्रूहि मे नेत्रजन्मनः अकाल मृत्युहरणम् अपमृत्युनिवारणम् शनि मंत्र प्रभेदाये तैर्युक्तं यस्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं। श्री शंकर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जय स्तोत्रं प्रवक्ष्यामि तवोऽधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकारणम् आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतंस्त्रेषु तच्छृणुस्व महेश्वरे ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् मोहग्रं मूर्धिं विन्यस्य मुखे वैवस्तवं न्यसेत् गले तु विन्यसेन्मन्दं बाह्वोर्महाग्रहं न्यसेत् यदि न्यसेन्महाकालं गुह्ये क्रीशतनुं न्यसेत् जान्वोत्तुण्डुचरं न्यास्त पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनोस्यार्वः पठेन्नरः कल्पादियुगभेदांश्च कराङ्गन्यासरूपिणः
कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रद्भवाद्याद्वान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः शौर्ये च नमस्तेस्तु गाण्डयोर्विन्यसेद्रुतुन् श्रावणं भावयेत् दक्षिणोर्नमः कृष्णानिभाय च महोग्राय नमो भारदं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्षाय चाश्विनं विन्यसेन्मुखे नमो नीलमुखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षं न्यसेत् ब्राह्मो महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वेचोदरे न्यसेत् मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा पूर्वोऽन्यसे चैत्रमासं नमः शिवों भवाय च वैशाखं विन्यसेत् जार्वो नमः संवर्तकाय च जङ्घयोर्भावये ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलो न्यसेत् न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावयेत् जङ्घो भयते शिष्टतमायते जानुद्येये घनिष्ठां च न्यसेत् कृष्णरुचे नमः उरुद्वये वारुणां न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेण्ड्रे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्रिस्त्रं नमः श्यामातराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् न्येषत्कृत्तिकां हृदये नमस्तेलप्रियाय च रोहिणीं भावयेद्यस्ते नमस्ते खड्गधारिणे मृगं न्येषद्वामहस्ते त्रिदण्डोल्लसिताय च दक्षोर्ध्वभावयेद्रोद्रं नमो वै बाणधारिणे पुनर्वसुं मूर्धध्व नमो वै चापधारिणे त्रिस्यं न्यसेद्वृक्षबाहो नमस्ते हरमन्यवे सर्पं न्यसेद्वामबाहो चोग्रचापायते नमः मद्यां विभावयेत् कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगर्क्षक् च नमः क्रूरग्रहाय च भावयेद्वृक्षनाशाय मर्यमाणस्वयोगिने भावयेद्वामनाशायां हस्तक्षमधारिणे नमः त्वांश्रं नसेद्वृक्षकर्णे कृशकान्नप्रियायते स्वातिम्ने सद्वामकर्णे नमो ब्रह्ममयायते विशाखं च दक्षनेत्रे नमस्ते ज्ञानदृश्यते विश्वम्भे भावयेक्षीर्षे सन्ध्यो कालायते नमः प्रीतियोगं भ्रुवोर्सन्धो महामन्दः नमोऽस्तु ते नेत्रयोः सन्धा वायुस्सम द्योगं भीष्मायते नमः सौभाग्यं भावयेन्नाशा सन्धो फलासनाय च शोभनं भावयेत्कर्णे सन्धो पिण्यात्मने नमः नमः कृष्णयातिगण्डं हनुसन्धो विभायते नमो निर्मांसदेहाय सुकर्माणं शिरोधरे घृतिं न्येषद्वृक्षबाहो पृष्ठे छायासुताय च तन्मूलसन्धो शूलं च न्यसेद्रुग्रायते नमः तत्कुर्परे न्यसेद्गण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तङ्गुलिमूलसन्धो ध्रुवो तदङ्गुलीमूल सन्धो कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धो भूतसन्तापिने नमः
तत्कुरुपरे न सेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यातिपातं कराग्रेषु न्यसेत्कालकृते नमः। वरीयांसं दक्षपार्श्व सन्धो कालात्मने नमः। परिघं भावयेद्वाम पार्श्वसन्धो नमोऽस्तु ते। न सेदृक्षोरुसन्धो च शिवं वैकालसाक्षिणे। तज्जानो भावयेत्सिद्धिं महादेहाय ते नमः। साध्यं न्यसेच्च तद्गुल्फ सन्धो घोराय ते नमः। न सेत्तदङ्गुलीसन्धो शुभं रौद्राय ते नमः। न्यसेद्वामारुसन्धो च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः। इन्द्रे तद्गुल्फसन्धो च योगाधीशाय ते नमः। न्यसेदङ्गुलीसन्धो नमो भव्याय वैधृतिं। चर्मणि भवकर्णं भावयेद्रज्वने नमः। बावलं भावयेद्रक्ते संहारक नमोऽस्तु ते। कौवलं भावयेद्रस्थिं नमस्ते सर्वभक्षिणे। तैतिलं भावयेन्मनसे आममांसप्रियाय ते। गरं न्यसेद्वपायां च सर्वग्रासाय ते नमः। न सेद्वर्जितं मज्जायां सर्वान्तक नमोऽस्तु ते। वीर्ये विभावये दृष्टिं नमो मुन्यग्रतेजस। नमो मन्युग्रतेजस। रुद्रमित्रपितृवसु वारिण्येताञ्च पञ्चज। मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः। खगेशाय च खस्थाय खेचराय स्वरूपिणे। पुरुहूत सत्मखे विश्ववेदो विधुंस्तथा। मुहूर्तांश्च वामपाद नखेषु भावयेन्नमः। त्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्निनक्तं चरांश्चैव वरुणार्य नमो नकान्। मुहूर्तांश्च दक्षहस्त नखेषु भावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्ष दृश्यते। वक्राय चात्रिक्रूराय नमस्ते वामदृश्यते। नमस्ते वामदृश्यये। वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिशाहिर्बुध्नपूषां जपस्द्रष्टांश्च भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे। राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत्। ऊर्ध्वहस्तदक्षनेखस्वत्यकालाय ते नमः। तुलच्चस्थाय सौम्याय नक्रकुम्भगृहाय च। समीरत्वष्टजीवांश्च विष्णुतिग्मदुतिन्यसेत्। ऊर्ध्ववामहस्तनखेस् वन्यग्रहनिवारिणे। तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च न्यसेद्भीमदृशे नमः। सोमवारं न्यसेदास्ये नमो मृत्प्रियाय च। भौमवारं न्यसेत्स्वान्ते नमो ब्रह्मस्वरूपिणे। मेढ्रं न्यसेत्सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मलद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिका न्यसेत्केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालनुम्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनादन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं
मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता चन्द्रिशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो सराधिपः चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः क्षतजस्तामसी शोभे स्थिरात्मा विद्युतायुतुः नमन्तो मनुरित्येषः सनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः त्रस्य मृत्युर्भयं नैव शतवर्षावधिप्रिये ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकः दिवासौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत् जन्मर्षे च सदा सौरिर्जपेदेतत्सहस्रकं वेधगे वामवेधे वा जपेदर्धसहस्रकं द्वितीये द्वादशे मन्दे तनवाचाष्टमेऽपि वा तत्र दासो भवेद्यावत् पठेत्तावद्रिनावधि चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयं वाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकालालये पीठे ह्यथवा जलसन्निधौ पुण्यक्षेत्रे स्वत्थमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं सत्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातःकाले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टृभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वार्योर्देशे देशान्तरेऽथवा न काले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं सनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं
तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित् इति मार्तण्डभैरवतन्त्रे महाकालशनिमृत्युञ्जयस्तोत्रं सम्पूर्णम्। अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इद्रिदानि च नेतारो दक्षमारी च योस्तथा सप्तर्षीणां तथान्यस्यां ता नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रं सोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायुन्योर्भसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत् एतद् शेषतः ये तु तेजस् ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युज्यन्मदाश्रयः असंशयसमग्रं मा यथा याज्ञसिति शृणु ज्ञानं तेऽहं सविज्ञानमिदं वच्छाम्यशेषतः यज्ञात्वा नेह भूयो नज्ञ ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कच्चिद्यत्तति सिद्धये यततामपि सिद्धानां कञ्चिन्मा वेत्ति तत्त्वतः भूमिरापो नलो वायुः खङ्मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्राकृतिरष्टधा अपरेयमितस्तज्ञा प्रकृतिं वृद्धि मे परां जीवभूता महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहङ्कृत्सन्न्यस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जयः मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं ऋषि पुण्यो गन्धः पृथिव्यां च तेजस्यास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां वृद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव शक्तिका भावा राजसास्तामसाश्च ये मत एवेति तान् विद्धि न त्वहं तेषु ते मये त्रिभिर्गुणमये भार्वै रैभिः सर्वमिदं जगत् मोहितं नाभिजातानि
मामेभ्यः परमव्ययम् दैवीहोषा गुणमये मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमः मायया पृहतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जानः सुकृतिनोऽर्जुनः आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमागतिम् बहूनां जन्मनामन्ते ज्ञानवान् मा प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामस्तैस्तैर्हृतज्ञानः प्रपद्यन्तेऽन्यदेवतः तं तं नियमास्थाय प्रकृत्या नियतः स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्राद्धां तामेव विदधात्मयः स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां स्तब्धवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्त्या यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्यक्तमनन्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजातानि लोको मामजमव्ययम् देवाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कञ्चनम् इच्छाद्वेषसमुत्थेन द्वन्द्वामोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यन्ति ये ते ब्रह्म तद्विदुः कृत्स्नं मध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु संस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भगवद्ज्ञानयोगो नाम सप्तमोऽध्यायः। ॐ शनैश्चराय नमः। अथ शनैश्चरस्तोत्रम् विनियोगः। श्रीगणेशाय नमः। अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरप्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां
तस्मै नमः श्रीरविनन्दनाय। सुरः सुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्दानैर्लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाते तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारी गजुःसाममूर्ते तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रन्ध्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। अथ महाकाल शनि मृत्युञ्जय स्तोत्रम् विनियोगः। ओम अस्य श्री महाकाल शनि मृत्युंजय स्तोत्र मंत्रस्य पिप्पलादर्शी अनुष्टुप छंदो महाकाल शनिर्देवता संबीजं मायशक्ति कालपुरुषायिते कीलकं मम अकाल मृत्युर्निवारणार्थे पाठे विनियोगः। श्री गणेशाय नमः। नीलाद्रिशोर्भाञ्जितदिव्यमूर्तिः खड्गो त्रिदण्डे सरचापहस्तः शम्भुर्महाकालशनिः पुरारेर्जयात्यशेषासुरनाशकारे मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्वितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अपमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं
शने मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणम् शनिमन्त्रप्रभेदाये तैर्युक्तं यस्तवं शुभं प्रतिनाम चतुर्यन्तं नमोऽन्तं मनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवोऽधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकारणाम् आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतंस्त्रेषु तच्छृणुस्व महेश्वरे ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् मोहोग्रं मूर्धिं विन्यस्य मुखे वैवस्तवं न्यसेत् गले तु विन्यसेन्मन्दं बाह्वोर्महाग्रहं न्यसेत् यदि न्यसेन्महाकालं गुह्ये क्रीशतनुं न्यसेत् जान्वोत्तुण्डोचरं न्यास्त पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात् कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनोस्यार्वः पठेन्नरः कल्पादियुगभेदांश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रद्भवाद्याद्वान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः शौर्ये च नमस्तेस्तु गाण्डयोर्विन्यसेद्रुतुन् श्रावणं भावयेत् दक्षिणोर्नमः कृष्णानिभाय च महोग्राय नमो भारदं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्षाय चाश्विनं विन्यसेन्मुखे नमो नीलमुखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षं न्यसेत् ब्राह्मो महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वेचोदरे न्यसेत् मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा पूर्वोऽन्यसे चैत्रमासं नमः शिवों भवाय च वैशाखं विन्यसेत् जार्वो नमः संवर्तकाय च जङ्घयोर्भावये ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलो न्यसेत् न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावयेज्जङ्घो भयते शिष्टतमायते जानुद्येये घनिष्ठां च न्यसेत् कृष्णरुचे नमः उरुद्वये वारुणां न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेण्ड्रे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्रिस्त्रं नमः श्यामातराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् न्येषत्कृत्तिकां हृदये नमस्तेलप्रियाय च रोहिणीं भावयेद्यस्ते नमस्ते खड्गधारिणे मृगं न्येषद्वामहस्ते त्रिदण्डोल्लसिताय च दक्षोर्ध्वभावयेद्रोद्रं नमो वै बाणधारिणे पुनर्वसुं मूर्धध्व नमो वै चापधारिणे त्रिस्यं न्यसेद्वृक्षबाहो नमस्ते हरमन्यवे सर्पं न्यसेद्वामबाहो चोग्रचापायते नमः मद्यां विभावयेत् कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगर्क्षक् च नमः क्रूरग्रहाय च भावयेद्वृक्षनाशाय मर्यमाणस्वयोगिने
भावयेद्वामनासायां हस्तक्षमधारिणे नमः। त्वांश्रं न सेदृक्षकर्णे कृशकान्न प्रियायते। स्वातिम्ने सद्वामकर्णे नमो ब्रह्ममयायते। विशाखं च दक्षनेत्रे नमस्ते ज्ञानदृश्यते। विश्वम्भे भावयेक्षीर्षे सन्ध्यो कालायते नमः। प्रीतियोगं भ्रुवोर्सन्धो महामन्दः नमोऽस्तु ते। नेत्रयोः सन्धा वायुस्सम योगं भीष्मायते नमः। सौभाग्यं भावयेन्नासा सन्धो फलासनाय च। शोभनं भावयेत्कर्णे सन्धो पिण्यात्मने नमः। नमः कृष्णयातिगण्डं हनुसन्धो विभायते। नमो निर्मांसदेहाय सुकर्माणं शिरोधरे। घृतिम्ने सदृक्षबाहो पृष्ठे छायासुताय च। तन्मूलसन्धो शूलं च न्यसेदृग्रायते नमः। तत्कुर्परे न्यसेद्गण्डे नित्यानन्दायते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तङ्गुलिमूलसन्धो ध्रुवो तदङ्गुलिमूलसन्धो कृष्णायते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणं तन्मूलसन्धो भूतसन्तापिने नमः। तत्कुर्परे नसेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यातिपातं कराग्रेषु न्यसेत्कालकृते नमः। वरीयांसं दक्षपार्श्व सन्धो कालात्मने नमः। परिघं भावयेद्वाम पार्श्वसन्धो नमोऽस्तु ते। नसेदृक्षोरुसन्धो च शिवं वैकालसाक्षिणे। तज्जानो भावयेत्सिद्धिं महादेहायते नमः। साध्यं न्यसेच्च तद्गुल्फ सन्धो घोरायते नमः। न्यसेत्तदङ्गुलिसन्धो शुभं रौद्रायते नमः। न्यसेद्वामारुसन्धो च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः। इन्द्रे तद्गुल्फसन्धो च योगाधीशायते नमः। न्यसेदङ्गुलिसन्धो नमो भव्याय वैधृतिं। चर्मणि भवकर्णं भावयेद्रज्वने नमः। बावलं भावयेद्रक्ते संहारक नमोऽस्तु ते। कौवलं भावयेद्रस्थिं नमस्ते सर्वभक्षिणे। तैतिलं भावयेन्मनसे आममांसप्रियायते। गरं न्यसेद्वपायां च सर्वग्रासायते नमः। नसेद्वर्जितं मज्जायां सर्वान्तक नमोऽस्तु ते। वीर्ये विभावयेद्दृष्टिं नमो मुन्यग्रतेजसा। नमो मन्युग्रतेजस। रुद्रमित्रपितृवसु वारिण्येताञ्च पञ्चज। मुहूर्तांश्च दक्षपाद नखे सुभावयेन्नमः। खगेशाय च खस्थाय खेचराय स्वरूपिणे। पुरुहूत सत्मखे विश्ववेदो विधुंस्तथा। मुहूर्तांश्च वामपाद नखे सुभावयेन्नमः। त्यव्रताय सत्याय नित्यसत्यायते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्निनक्तं चरांश्चैव वरुणार्य नमो नकान्। मुहूर्तांश्च दक्षहस्त नखे सुभावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्ष दृश्यते। वक्राय चात्रिक्रूराय नमस्ते वामदृश्यते। नमस्ते वामदृश्यये। वामहस्त नखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिशाहिर्बुध्नपूषा जपस्द्रष्टांश्च भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे। राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत्। ऊर्ध्वहस्तदक्षनेखस्वत्यकालायते नमः। तुलच्चस्थाय सौम्याय
नक्रकुम्भगृहाय च समीरत्वष्टजीवांश्च विष्णुतिग्मद्युतिन्यसेत् ऊर्ध्ववामहस्तनखे वन्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेद्भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृत्प्रियाय च भौमवारं न्यसेत्स्वान्ते नमो ब्रह्मस्वरूपिणे मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तुते घटिका न्यसेत्केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालनुम्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनादन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता चन्द्रिशो रुद्रडाकिन्या क्रान्तश्चण्डी स उच्यते विद्युदाकलितो नद्यां समारूढो सराधिपः चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः क्षतजस्तामसी शोभे स्थिरात्मा विद्युतायुतुः नमन्तो मनुरित्येषः सनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः त्रस्य मृत्युर्भयं नैव शतवर्षावधिप्रिये ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकः दिवासौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत् जन्मर्षे च सदा सौरिर्जपेदेतत्सहस्रकं वेधगे वामवेधे वा जपेदर्धसहस्रकं द्वितीये द्वादशे मन्दे तनवाचाष्टमेऽपि वा तत्र दासो भवेद्यावत्
पठेत्तावद्रिनावधि चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेद्दावृत्तिसङ्ख्यया शतमेकं त्रयं वाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकालालये पीठे ह्यथवा जलसन्निधौ पुण्यक्षेत्रे स्वत्वमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं सत्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातःकाले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टृभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वार्योर्देशे देशान्तरेऽथवा न काले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं सनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित् इति मार्तण्डभैरवतन्त्रे महाकालशनिमृत्युञ्जयस्तोत्रं सम्पूर्णम्। अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इद्रिदानि च नेतारो दक्षमारी च योस्तथा सप्तर्षीणां तथान्यस्यां ता नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रं सोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायुन्योर्भसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यः स्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत् एतद् शेषतः ये तु तेजस् ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युज्यन्मदाश्रयः असंशयसमग्रं मा यथा याज्ञसिति शृणु ज्ञानं तेऽहं सविज्ञानमिदं वच्छाम्यशेषतः यज्ञात्वा नेह भूयो नज्ञ ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कच्चिद्यत्तति सिद्धये यततामपि सिद्धानां कञ्चिन्मा वेत्ति तत्त्वतः भूमिरापो नलो वायुः खङ्मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्राकृतिरष्टधा अपरेयमितस्तज्ञा प्रकृतिं वृद्धि मे परां जीवभूता महाबाहो ययेदं धार्यते जगत्
एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहङ्कृत्सन्न्यस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जयः मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं ऋषि पुण्यो गन्धः पृथिव्यां च तेजस्यास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां वृद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव शक्तिका भावा राजसास्तामसाश्च ये मत एवेति तान् विद्धि न त्वहं तेषु ते मये त्रिभिर्गुणमये भार्वै रैभिः सर्वमिदं जगत् मोहितं नाभिजातानि मामेभ्यः परमव्ययम् दैवीहोषा गुणमये मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमः मायया पृहतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मा जानः सुकृतिनोऽर्जुनः आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ महं स च ममं प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमागतिम् बहूनां जन्मनामन्ते ज्ञानवान् मा प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामस्तैस्तैर्हृतज्ञानः प्रपद्यन्तेऽन्यदेवतः तं तं नियमास्थाय प्रकृत्या नियतः स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्राद्धां तामेव विदधात्मयः स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तब्धवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्त्या यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्यक्तमनन्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजातानि लोको मामजमव्ययम् देवाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कञ्चनम् इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मा दृढव्रताः जरामरणमोक्षाय
मामाश्रित्य यन्ति ये ते ब्रह्म तद्विदुः कृत्सं मध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भगवद्ज्ञानयोगो नाम 7मोऽध्यायः।